ಬೊಕ್ಕ ಪ್ರದ್ವಿ ಪೂರ. ಮಾತ ಬಂಧುಲೆಗ್ಲ ನಾಗರ ಪಂಚಮಿದ ಎಡ್ಡೆಪ್ಪುಲು. ಇತ್ತೆ ಎಂಕುಲು ತನು ಪಾಡ್ರೆ ಪೋವೊಂದುಲ್ಲ, ಯಾನ್ ಮಾಮಿ ಪ್ರದ್ವಿ. ಎಂಕ್ಲೆ ದೂರ ಪೋವರೆ ಮುಲ್ಪನೆ ಕೈತಲ್. ಇತ್ತೆ ಗಂಟೆ 12:30 ಬೈದು. ಅಂಚೆ ಭಟ್ರು ಬರ್ನ ಲೇಟ್ ಆಂಡ, ಪೂರ ಕಡೆಟ್ ತನು ಪಡ್ದು ಬರ್ನ ಲೇಟ್ ಆಂಡ, ಅಂಚೆ ಮಧ್ಯಾಹ್ನ ಆತುಂಡು ಇತ್ತೆ. ಮಹಾರಿಕೆ ಶ್ರೀ ಸರ್ಪಾದಿ ಅಷ್ಟಮಾಸರಿಕ್ತಾಯಾಂ ಶುಭವಾರ ಶುಭನಕ್ಷ ಶುಭಯೋಗ ಶುಭಕರಣ ವಿಶೇಷಣ ವಿಶಿಷ್ಟಾಯಾಂ ಶುಭ ಅಸ್ಮಾಕಂ ಸುಕುಟುಂಬಾನಾಂ ಕ್ಷೇಮಸ್ಥೈರ್ಯ ವಿಜಯಾಭಯ ಆಯುರಾರೋಗ್ಯ अस्माकं च कुटुम्बानां क्षेमस्थैर्य विजयाभय आयुरारोग्यानन्द ऐश्वर्याभिवृद्ध्यर्थं धर्म अर्थकाममोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं चतुर्भिस्तोमं घृतमदक्षिणमसि इतस्तयादिकेह शृणः शिशोनय कलशदेवताभ्यां नमः। ज्ञानाधिपजार पूजां समर्पयामि। शङ्खभुजाङ्करिषन्नो देवीरभिषयापहोमवन्तु विजये शयो रविशवन्तरः त्वं पुरः करोत् मन्नो मिश्रणविग्रहकर पूजितैः सर्वदैः पाञ्चजन्यमोषधे शङ्खतीर्थेन कलशोदके कञ्चिन्निक्षितो पूजाग्रामं प्रोक्षदेवामात्मनं प्रोक्षते पुनः शङ्खजनं पुरायित्वा हि ओम् अग्निमण विश्वामित्रो मदशन्दग्निर्गायत्री मलापकस्नाने विनियोगः। ॐ अग्निमेव पुरोहितं यज्ञस्य देवं निहोतहं सस्यद्वारिषि ॐ शन्नो देवीरभीष्टयापो भवन्तु बीजये संयोरभीषमन्त्रहं पराग्रोत्तमं विष्णुविग्रहकरपूजितैः सर्वदैवेषां पाञ्चजन्यनमोऽस्तु ते। शङ्खतीर्थेन कलशोदके कञ्चिन्नित्यबहुजाद्राणि प्रोक्षः देवामात्मानां प्रोक्षत पुनः शङ्खजलं पुरायित्वा हि ओम कृवलविश्वामित्रमदुषन्दग्निगायत्रीमात्मानि विनियोगः ह्यस्तगुरुनागेन्द्राय नम्रताभिषेकस्नानां समर्पयामि। ॐ ग्रहाहिं पशूनां प्रतिष्ठा प्रतिष्ठाम् असुनीते पुनरस्मासु चक्षो पुनः प्राणामि होनां दै समर्पयामि। ॐ यों वस्त्राणि सातिवरचिद्रमन्तवसर्गवातिरतानि मित्रा वरुणो सचेथे वस्त्रग्मं समर्पयामि। ॐ गन्धद्वारान्द्रादर्शामि विश्वां ईश्वरीं सर्वभूतानां तमीह पौह्वये श्रियं गन्धं समर्पयामि। ॐ अक्षतप्राक्षतप्रियमेधा सोवर्चथ अर्चन्तु पुत्रकां तवरन्न दृष्ट्वा च दाक्षतां समर्पयामि। ॐ आयनेथे परायणे गुरुवारोहं पुष्पणेः रथश्च पुण्डरीकाणि समुद्रस्य ग्रहाहिने पुष्पाणिं समर्पयामि। ॐ द्वादशां पूजां करिष्य। ॐ केशवाय नारायण माधवाय गोविन्दाय नमः विष्णुवे नमः विष्णुधराय नमः वामने नमः त्रिविक्रमाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः द्वादशां पूजां समर्पयामि। ॐ ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि स्वागतं पादारविन्दयोः पाद्यं पाद्यं समर्पयामि अर्घ्यवर्घ्यं समर्पयामि स्नानं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि। ॐ गन्धद्वारान्द्रादर्शां नित्यपुष्पां करीं सर्वभूतानां तमीह पौह्वये श्रियं गन्धं समर्पयामि। ॐ अर्चत प्रार्चत प्रियमेधा वामने नमः त्रिविक्रमाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीमन्महाविष्णुवे नमः द्वादशनां पूजां समर्पयामि। ॐ ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि स्वागतं पादारविन्दयोः पाद्यं पाद्यं समर्पयामि अर्घ्यमर्घ्यं समर्पयामि स्नानं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धं समर्पयामि अक्षतां समर्पयामि अथ पुष्पाणिं समर्पयामि धूपमाघ्रापयामि। ॐ करवः तेजो दीपो हिं प्रदर्शति। ಕೆಲವ್ರದ್ದೆಲ್ಲ ಈಗ ಒಂದು ಒಂದೊಂದು ಫೋನ್ ಮಾಡುವ ವ್ಯಾಪಾರದವ್ರಿಗೆ ಅವ್ರು ಗಮ್ಮತ್ತು ಅಂದ್ರೆ ಫೋನ್ ಮಾಡಿದ್ದೆಲ್ಲ ಸಮ, ಅವ್ರು ಬಂದದ್ದೇ ತಡ, ನಾವು ಬೇಕು ಅಂತ. ಪ್ರಿಯಮೇಧ ಸೋವಕ್ಷಧಾನ್ ಅರ್ಚಂತಪತ್ರಕಾಮತಪರನ್ನ ದ್ರಶ್ನೋಚಸಾನ್ ಓಂ ಧ್ರುವಾಧ್ಯೋ ಧ್ರುವಾ ಸಾ ಪರ್ವತಾ ಇಮೆ ಧ್ರುವಂತೆ ರಾಜಾ ವರುಣೋ ಧ್ರುವಂ ದೇವೋ ಬೃಹಸ್ಪತಿಃ ಧ್ರುವಂತಿಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ರಾಷ್ಟ್ರಂದಾಮಿ. ಉಪವೀतं ಸಮರ್ಪಯಾಮಿ ಆಭರಣं ಸಮರ್ಪಯಾಮಿ ಗಂಧಂ ಸಮರ್ಪಯಾಮಿ।